हरिहरेश्वरस्य मम च कथम् एषः आत्मीयसम्बन्धः वर्धमानः अस्ति इति अचिन्तयत् अनन्तेशः। अनन्तेशस्य गृहस्य अभिमुखम् एव अस्ति हरिहरेश्वरस्य गृहम्। वर्षात् पूर्वं तत्र स्वगृहं निर्माय सकुटुम्बं वसति हरिहरेश्वरः। अनन्तेशः तु 10 वर्षेभ्यः पूर्वमेव स्वगृहं निर्माय अत्र वासम् आरब्धवान्। हरिहरेश्वरस्य गृहे तस्य पत्नी माधवी, पुत्रः सुरेश्वरः, स्नुषा माधुरी, पौत्री वर्णिनी च निवसन्ति। गृहप्रवेशदिने हरिहरेश्वरः स्वयम् आगत्य सानुरोधं निमन्त्रितवान् इत्यतः भोजनाय गत्वा शुभाशयान् उक्त्वा आगतवान् आसीत् अनन्तेशः। तदनन्तरं तु कदाचित् मार्गे मेलनावसरे मन्दहासविनिमयमात्रं प्रवर्तते स्म। 3 वर्षेभ्यः पूर्वम् अनन्तेशस्य पत्नी दिवङ्गता। पुत्रः तु सपरिवारं निवसति अमेरिकादेशे, अतः एकाकितया निवसति अनन्तेशः। उद्यानकार्येण, पठनलेखनादिना वा कार्यालयतरसमयं यापयति सः इत्यतः तस्य जनसम्पर्कः अत्यल्पः एव। किन्तु उभयोः गृहयोः आत्मीयसम्बन्धं परिकल्पितवती हरिहरेश्वरपौत्री 3 वर्षीया वर्णिनी। कदाचित् पाटलपुष्पैः आकृष्टा सा अनन्तेशस्य गृहम् आगता। तस्मिन् दिने तस्यै पाटलपुष्पं ससन्तोषं प्रादात् अनन्तेशः। पाकक्रीडार्थं तं सानुरोधम् आहूतवती सा। तां खेदयितुम् अनिच्छन् अनन्तेशः घण्टां यावत् तया सह अक्रीडत्। ताम् अन्येषु गृहेषु अन्वेष्य कुत्रापि अप्राप्य अत्र आगता माधुरी पुत्रीं सप्रीति तर्जयित्वा अनन्तेशं चायपानाय स्वगृहं प्रति निमन्त्रितवती। तावता स्वगृहस्य द्वारे स्थित्वा हरिहरेश्वरः अपि आगम्यताम् अनन्तेशवर्य, सर्वे सम्भूय चायं पिबाम इति निमन्त्रितवान्। इदानीम् अगमनं शिष्टाचाराय न इति विचिन्त्य तस्मिन् दिने चायपानाय अगच्छत् अनन्तेशः। हरिहरेश्वरस्य पत्नी माधवी महत्या प्रीत्या स्वागतीकृतवती। चिरपरिचितस्य बन्धोः विषये इव आदरः दर्शितः तया। अनन्तेशः यदा गतः तदा पुत्रः सुरेश्वरः अपि गृहे आसीत्। सर्वे जल्पन्तः, चायं पीतवन्तः। सुखदुःखादिविषये किञ्चित् कालं सम्भाषणं प्रवृत्तम्। रात्रिभोजनं समाप्य एव गन्तव्यं भवता इति अनिरोधपूर्वकम् अवदत् माधवी। मया स्वयं पच्यते, अद्य भोजनम् अत्र मास्तु, पुनः कदाचित् आगमिष्यामि इति अवदत् अनन्तेशः। भवन्तः पुरुषाः कीदृशं पाकं कुर्युः इति अहं जानामि। भवदर्थं विशेषश्रमेण तु पाकः न क्रियते अस्माभिः इति वदन्ती माधवी तस्य गमनं सर्वथा निरुद्धवती। अतः रात्रौ तत्र भोजनं कृत्वा एव निर्गमनम् अनन्तेशेन। अग्रे यदा नैकट्यं प्रवृद्धं तदा केनापि व्याजेन हरिहरेश्वरगृहीयाः भोजनार्थम् अल्पाहारार्थं वा तस्य निमन्त्रणम् आरब्धवन्तः। अनेन क्रियमाणं निराकरणम् अकिञ्चित्करं भवति स्म। कदाचित् उपाहारः सारक्वथितादिकं वा एतस्य गृहं प्रति प्रेष्यते स्म। स्नेहबन्धः भङ्क्तुम् अशक्यः इत्यतः अनन्तेशः अपि अनन्यगतिकतया एतत् अङ्गीकरोति स्म। प्रतिस्पन्दरूपेण एषः अपि तदा तदा शाकं, फलं वा क्रीत्वा ददाति स्म। हरिहरेश्वरगृहीयाः अत्र आक्षेपं दर्शयन्ति स्म। प्रीतिपूर्णः आक्षेपः परस्परं प्रियः एव भवति स्म इत्यतः उभयपक्षीयाः अपि ततः कञ्चित् सन्तोषमेव अनुभवन्ति स्म। असौख्यादिकाले परस्परं साहाय्यं तु उभयथा अपि प्राप्यते स्म। कदाचित् अनन्तेशे सप्ताहं यावत् अस्वस्थे माधवी बन्धुनिर्विशेषं तस्य सेवां कृतवती। सुरेश्वरः रात्रौ तस्य पार्श्वे शयनं कुर्वन् पितुः इव सेवां कृतवान्।
कदाचित् हरिहरेश्वरे अपघातेन व्रणिते विरामं स्वीकृत्य अनन्तेशः चिकित्सालयं नीत्वा सेवां कृतवान्। वर्णिन्यां कुचेष्टपरताम् आश्रित्य हस्तभङ्गं प्राप्तवत्याम् अश्रूणि स्रावयन् अनन्तेशः पौत्री निर्विशेषं तस्याः विषये अवधानं दत्तवान्। उभयोः कुटुम्बयोः आत्मीयतायां प्रवृद्धायाम् अनन्तेशः अचिन्तयत्, एतस्य लाभः मया एव आधिक्येन प्राप्तः इति। पत्न्याः मरणस्य अनन्तरं या बाह्यविमुखता आसीत् सा एतस्मात् सम्बन्धात् किञ्चित् अपगता। पुत्रः पौत्रः इत्यादयः सुदूरे निवसन्ति इत्यतः जायमानं दुःखम् अपि अपगतम्। एतादृशाः प्रतिवेशिनः भाग्येन एव प्राप्यन्ते इति असकृत् चिन्तयति स्म सः। सुरेश्वरः सङ्गणकसंस्थायाम् उद्योगी। तस्य सामर्थ्यातिशयं दृष्ट्वा प्रबन्धकत्वेन पदवृद्धिं कृत्वा तदीया संस्था आदिशत् यत् पक्षाभ्यन्तरे आस्ट्रेलिया देशं गत्वा नूतनतया आरब्धायाः तत्रत्यायाः शाखायाः निर्वहणं चिन्तनीयम् इति। पदवृद्धिः भवति इति सन्तोषः, किन्तु मातापितरौ त्यक्त्वा गन्तव्यं खलु इति चिन्ता अपि। विदेशं गत्वा महद्धनं सम्पादनीयम् इति तीव्रा आशा अपि नास्ति तस्य। अतः सः चिन्तयन् आसीत् पदवृद्धिमेव निराकरिष्यामि इति। तदा अनन्तेशः अबोधयत्, तादृशी मूर्खता न आचरणीया। भवन्तम् अपृष्ट्वा विदेशे प्रबन्धकस्थाने नियुक्तिः आदिष्टा अस्ति संस्थया। एतस्य तात्पर्यं यत् अस्याः नियुक्तेः तिरस्करणविकल्पः भवतः पुरतः नास्ति इति। एवं स्थिते अपि भवान् यदि तत्र गमनं निराकुर्यात् तर्हि भाविनी काले विपरिणामः भवेत्। विशेषतः विश्वासपात्रता भवतः अपगच्छेत्। अतः विदेशं प्रति गमनमेव वरम्। मातापितरौ परमवृद्धौ तु न, अतः परावलम्बिता नास्ति तयोः। यदि कदाचित् साहाय्यम् आवश्यकं स्यात् तर्हि अहम् अस्मि एव। अन्ये बन्धुमित्रादयः अपि सन्ति, अतः भवान् निश्चिन्ततया गच्छतु इति। एतस्य बोधनस्य कारणतः मातापित्रोः सहमतिकारणात् च विदेशं प्रति गमनम् अभ्युपगतवान् सुरेश्वरः। एकाकितया गमनं वरम् उत सकुटुम्बम् इति प्रश्नः यदा उत्थितः तदा अनन्तेशः अवदत्, 2-3 वर्षाणि तत्र स्थातव्यं भवेत्येव, अतः सकुटुम्बं गमनमेव वरम् इति। एतस्मात् सुरेश्वरः सकुटुम्बम् आस्ट्रेलियां गतवान्। अथ कदाचित् रात्रौ सुखेन सुप्तः हरिहरेश्वरः प्रातः उत्थातुं पत्नीम् आह्वातुं वा अशक्तः अभवत्। 8 वादने अतीते अपि तेन किमर्थं न उत्थितम् इति द्रष्टुं गता माधवी तदीयां दुरवस्थां दृष्ट्वा दिग्भ्रान्ता सती दूरवाण्या अनन्तेशम् आह्वयत्। झटिति तत्र आगतः अनन्तेशः एतत् पक्षवातपीडातः एव प्रवृत्तम् इति ज्ञात्वा अविलम्बेन हरिहरेश्वरं वैद्यालयम् अनयत्। वैद्यालये परीक्षणं कृत्वा वैद्याः अवदन्, मस्तिष्के जातः रक्तसञ्चार अवरोधः एव अत्र कारणम् इति। चिकित्सया सहैव अनेकविधानि परीक्षणानि अपि कारितानि। सर्वविधं वृत्तं परिशील्य वैद्यगणेन निर्णीतं यत् मस्तिष्के जातः ग्रन्थिः रक्तसञ्चारम् अवरुणद्धि इत्यतः तन्नियन्त्रणाय अचिरात् एव शस्त्रक्रिया प्रवर्तेत इति। शस्त्रक्रिया न क्रियेत चेत् प्राणापायः। शस्त्रक्रिया अपि जागरूकतया निवर्तनीया, तत्रापि अपायसम्भावना अस्ति इति अवदन् ते। माधव्याः अनुज्ञां प्राप्य अनन्तेशः सुरेश्वराय दूरवाणीं कृत्वा प्रवृत्तं सर्वं निवेदितवान्। सुरेश्वरस्यापि दिग्भ्रान्तिः।
मया अधिकारिणाम् अनुज्ञां प्राप्य प्रयाणचीटिकां क्रीत्वा अविलम्बेन प्रस्थितं चेदपि तत्र प्राप्तिः तु दिनत्रयानन्तरमेव भवेत्। मम आगमनोत्तरं शस्त्रचिकित्सा कर्तुं शक्या चेत् तथा भवतु। ततः पूर्वमेव शस्त्रचिकित्सा निर्वर्तनीया चेत् भवान् एव अग्रे स्थित्वा सर्वं निर्वर्तयेत्। माता तु एतादृशस्य निर्वहणे अकुशला अधीरा च। शस्त्रचिकित्सार्थं यद् धनम् आवश्यकं भवेत् तत् अहं दास्यामि। मम आगमनं यावत् सर्वा व्यवस्था भवता एव निर्वोढव्या इति अवदत् सुरेश्वरः। वैद्यैः सह समालोच्य पुनः दूरवाणीं करिष्यामि इति उक्त्वा अनन्तेशः वैद्यैः सह समालोचितवान्। वैद्याः अभिप्रेतवन्तः यत् दिनद्वयाभ्यन्तरे वा शस्त्रचिकित्सायाः निर्वर्तनं वरम् इति। वैद्यानाम् एतम् अभिप्रायं दूरवाण्या सुरेश्वरम् अवदत् अनन्तेशः। सुरेश्वरः मुख्यवैद्येन सह सम्भाषणमपि अकरोत्। अन्ते निर्णीतं यत् अनन्तरदिने प्रातः शस्त्रचिकित्सायाः निर्वर्तनम् इति। सुरेश्वरः अनन्तेशम् अवदत्, विमानचिटिकायाः प्राप्त्यर्थं विशेषप्रयासं कुर्वन् अस्मि। तस्यां प्राप्तायाम् अहं सकुटुम्बं प्रस्थानं करिष्यामि। मम आगमनं यावत् भवता एव सर्वं निर्वोढव्यम् इति। भवता कापि चिन्ता करणीया नास्ति। अहं सर्वं निर्वक्ष्यामि। अत्र आगतः भवान् हसन्मुखं पितरं द्रक्ष्यति इति अवदत् अनन्तेशः। ततः तेन शस्त्रचिकित्सायाः निर्वर्तनविषये अवधानं दत्तं। शस्त्रचिकित्सातः पूर्वं यत् धनं देयं तदपि तेन स्वयं दत्तं। सर्वविधसन्नाहस्य अनन्तरं शस्त्रचिकित्सापत्रे यदा हस्ताङ्कनं करणीयं स्यात् तदवसरे माधवी उच्चैः विलपनं कृतवती। तां समाधाय एतादृशे अवसरे एव धैर्यधरणस्य महती आवश्यकता। अस्माकं विलपनं रोगिणी अधैर्यं जनयेत्। अतः दुःखं निग्रहणीयं यत्नेन। सुरेश्वरः एकदद्वदिनाभ्यन्तरे आगच्छेत्। सर्वं सुष्ठु भविष्यति अलं रोदनेन इति उक्त्वा तस्यां धैर्यम् अपूरयत् अनन्तेशः। दिनद्वये विशेषपरिशीलनाविभागे आसीत् हरिहरेश्वरः। तदभ्यन्तरे सुरेश्वरः सकुटुम्बम् उपस्थितः। तस्मात् माधव्याः धैर्यं प्रवृद्धम्। अपायसम्भावना अपगता इति उक्त्वा वैद्याः तृतीये दिने सामान्यरोगिविभागं प्रति हरिहरेश्वरस्य नयनाय अनुज्ञां दत्तवन्तः। हरिहरेश्वरः पत्न्या पुत्रस्नुषादिभिः च सह मन्दस्वरेण किञ्चित् सम्भाषणमपि अकरोत्। यद्यपि तत् न स्पष्टं तथापि आशाजनकं तु आसीत्। अतः गृहजनाः अल्पां निश्चिन्ततां प्राप्तवन्तः। किन्तु रात्रौ हठात् हरिहरेश्वरस्य स्वास्थ्ये विषमता दृष्टा। झटिति आपच्चिकित्साविभागं प्रति सः नीतः। पुनरपि अनेकविधानि परीक्षणानि प्रावर्तन्त। सर्वेषु एतेषु प्रचलत्सु एव दैवदुर्विपाकात् हठात् प्राणवियोगं प्राप्नोत्। एतस्मात् तद्गृहे अन्धकारः प्रसृतः। सर्वे गृहसदस्याः विलपन्ति। अग्रिमकर्तव्यविषये न कस्यापि अवधानम्। अनन्तेशः एव नेतृत्वं स्वीकृत्य सर्वाणि कार्याणि निरूढवान्। पितुः मरणं निवेद्य सुरेश्वरः 20 दिनात्मकं विरामं प्राप्तवान्। तस्य पुरतः महती समस्या तिष्ठति। अग्रे मातुः विषये किं क्रियेत इति। यदि सा इच्छेत् तर्हि विदेशं प्रति तां नेतुं सज्जः एव अस्ति सः। किन्तु एतं विषयं मातुः पुरतः कथं प्रस्तौमि इति तस्य चिन्ता। यदि सा विदेशं प्रति आगमनं न अङ्गीकुर्यात् तर्हि अत्र कथं निर्वहणम् इति चिन्ता अपि तं बाधते। कदाचित् सः स्वसमस्याम् अनन्तेशस्य पुरतः विवृतवान्। तदा अनन्तेशः अवदत्,
एतं विषयम् अहम् उपस्थापयिष्यामि उपायेन तस्याः पुरतः। अलं चिन्तया इति। हरिहरेश्वरः उद्योगावधौ एव दिवङ्गतः इत्यतः तदीयं कार्यालयं प्रति यत् पत्रं देयं तद्विषये सम्भाषणं कुर्वन् अनन्तेशः माधवीम् अपृच्छत्। 14 समाप्य सुरेश्वरेण तु प्रतिगन्तव्यमेव। तेन सह गमनाय भवती सज्जा स्यात् ननु? आत्मना सह नेतव्यमिति सुरेश्वरस्य इच्छा। उद्योगक्षेत्रं प्रति तेन तु गन्तव्यमेव। सः प्रतिगच्छतु नाम। अहम् अत्रैव स्थास्यामि, माधवी अवदत्। एकाकिन्याः अत्र वासः कष्टाय खलु? सुरेश्वरस्यापि निश्चिन्तता न भवेत्। इदानीं तेन सह भवत्याः गमनमेव वरम् इति ममापि भाति। सः वदति इतः गत्वा भारतं प्रति आगमनाय प्रयासः करिष्यते इति। किन्तु भारतं प्रति आगमनं तदधीनं नास्ति। उद्योगदात्र्या संस्थया निर्णेतव्यम्। सः यदा भारतम् आगच्छेत् तदा भवती तेन सह आगन्तुम् अर्हति। नैव, तत्र गमने नास्ति मम इच्छा। आर्यपुत्रेण श्रमेण आस्थया च निर्मितं गृहम् एतत्। तदीयः आत्मा निवसति अत्रैव, अतः मया अपि अत्रैव वासः करिष्यते। अस्य गृहस्य वासराहित्यसम्पादनं, भाटकाय अन्यस्मै दानं, विक्रयणं वा न इष्यते मया। तस्याः वचने यत् दार्ढ्यम् आसीत् तत् सुरेश्वरम् अवदत् अनन्तेशः। सद्यः तस्याः इच्छायाः विरुद्धं किमपि करणं मास्तु। सा अत्रैव तिष्ठतु नाम। अहं तु अस्मि एव। तस्याः विषये अधिकम् अवधानं दास्यामि। सा स्वस्थमनस्का तिष्ठेत् इत्येतत् एव मुख्यम् इति सः अवदत् सुरेश्वरम्। बहुधा चर्चायाः अनन्तरं सुरेश्वरः एतं प्रस्तावम् अङ्गीकृत्य 14 सकुटुम्बं निर्गतवान्। पुत्रस्नुषा पौत्रादीनां निर्गमनात् गृहं शून्यमिव जातम्। तथापि माधवी धैर्यच्युतिं न प्राप्तवती। मम साहाय्याय अनन्तेशवर्यः अस्ति इत्ययं विश्वासः तस्यां धैर्यम् अपूरयत्। अनन्तेशवर्यस्य साहाय्यम् अस्ति इत्येतत् सुरेश्वरे अपि निश्चिन्तताम् अजनयत्। माधव्याः विषण्णमनस्कतायाः निवारणाय अनन्तेशः विशेषास्थाम् अवहत्। दिने एकवारं वा तस्याः गृहं गत्वा सम्भाषणं कृत्वा चायं पीत्वा आगच्छति सः। भोजनाय अल्पाहाराय वा सा निमन्त्रयति चेत् निराकृतिं न दर्शयति। प्रतिदिनं प्रातः वायुविहाराय गमनसमये तामपि सः नयति। शाकादिकं क्रेतुं विपणिं प्रति तया सह गच्छति। पत्न्याः मरणस्य अनन्तरम् अनन्तेशः साहित्यक्षेत्रे आसक्तिं वर्धितवान् आसीत्। अतः बहूनि पुस्तकानि पठति स्म सः। इदानीं तु सः उत्तमानि पुस्तकानि पठितुं माधवीमपि प्रेरयति। तस्याः पठनस्य अनन्तरं पुस्तकस्य शैली, गुणवत्तादिविषये उभौ अपि चर्चां कुरुतः। नगरे साहित्यसम्बन्धाः उत्तमाः कार्यक्रमाः भवन्ति चेत् तत्र उभौ अपि गच्छतः। जनपदस्तरीय राज्यस्तरीय च साहित्यसम्मेलने अनन्तेशः तु प्रतिवर्षं भागं गृह्णाति स्म। एतस्मिन् वर्षे सः अनुरोधपूर्वकं माधवीम् अपि अनयत्। नगरे उत्तमाः सङ्गीतकार्यक्रमाः यत्र प्रवर्तन्ते तत्रापि तौ उपस्थितौ भवतः। एवमेव सार्धैकवर्षम् अतीतम्। पितुः आब्दिकसमये आगतः सुरेश्वरः मातुः भाविजीवनविषये अनन्तेशेन सह बहुधा चर्चाम् अकरोत्। माता साहित्यसङ्गीतादिकार्यक्रमेषु भागं गृह्णाति, नवोत्साहवती यत् दृश्यते ततः सन्तृप्तः अस्ति सुरेश्वरः। भारतं प्रति आगमनं सद्यः भवितुं न अर्हति इति तस्य चिन्तनम्। एकवारं यदा प्रार्थितं तदा संस्थया निराकृतिः दर्शिता।
पुनः अभ्यर्थनां तु करिष्यामि, किन्तु संस्था ताम् अभ्यर्थनां पुरस्कुर्यात् उत न इति तु न ज्ञायते इति अवदत् सः। प्रायः 5 वर्षाणाम् अनन्तरं सकुटुम्बम् आगतवान् अनन्तेशस्य पुत्रः प्रणीतः। वर्षद्वयात् पूर्वं कार्यालयकार्यार्थम् एकाकितया आगतः सः दिनद्वयं यावत् एव गृहे स्थातुं शक्तः आसीत्। इदानीं पत्न्या पुत्रेण सह च आगतः अस्ति सः मासात्मकं विरामं प्राप्य। तस्य आगमनस्य दिनद्वयात् पूर्वं माधवी अनन्तेशस्य गृहम् आगत्य स्वच्छताकार्यं निर्वर्तितवती कर्मकर्याः साहाय्येन। पाकशाला अपि सज्जीकृता तया। अनन्तेशः एतत् निवारयितुं प्रायतत, किन्तु माधव्या तु तत् निराकृत्य सर्वं निर्वर्तितम्। बहूनां वर्षाणाम् अनन्तरम् आगच्छन्ती अस्ति स्नुषा। यदि गृहं शोभाहीनं स्यात् तर्हि सा किं न चिन्तयेत्? सा तु अमेरिकादेशे कृतवासा अपि, अतः गृहस्य शोभा सज्जता च उत्तमा स्यात् चेदेव तस्याः मनः विकसेत्। एतम् अंशं मनसि निधाय अहं सर्वं करिष्यामि, भवता निराकृतिः न वक्तव्या, मध्ये चुञ्चुप्रवेशः अपि न करणीयः इति उक्तवती सा। गृहम् आगतः प्रणीतः तत्पत्नी चिदीशा च गृहस्य व्यवस्थां दृष्ट्वा सन्तुष्टौ आश्चर्यान्वितौ च। गृहिणीहीनता यथा सर्वथा न ज्ञायेत तथा दृश्यते गृहव्यवस्था इति अवदत् चिदीशा। सर्वं माधव्याः हस्तक्षेपात् सम्पन्नम् इति अवदत् अनन्तेशः। यस्मिन् दिने तैः आगतं तस्मिन् दिने भोजन अल्पाहारादिकं माधव्याः गृहे एव सम्पन्नम्। अनन्तरदिने माधवी एव अनन्तेशस्य गृहम् आगत्य पाकादिकं सज्जीकृतवती। ततोऽग्रे अपि माधवी स्वगृहं प्रति सर्वान् निमन्त्रयति स्म, पाकादिकं सज्जीकृत्य प्रेषयति स्म वा। अनन्तेशः प्रतिपदं तस्याः अभिप्रायं पृच्छति स्म। गृहे माधव्याः एतादृशं स्वातन्त्र्यं दृष्ट्वा प्रणीतः चिदीशा च महत् आश्चर्यं प्राप्तवन्तौ। कदाचित् पित्रा सह वायुविहारार्थं गतः प्रणीतः श्रमपरिहाराय उद्याने उपाविशत्। तदवसरे तेन पिता पृष्टः, माधवीवर्या पुत्रेण सह किमर्थं न गता? अनुरूपदाम्पत्यम् आसीत् तस्याः। पत्युः हठात् वियोगं प्राप्य सा नितरां विषण्णा। पत्या श्रमेण प्रेम्णा च यत् गृहं निर्मितं तस्मात् अन्यत्र वासः तस्याः सम्मत्यै न जातः। अतः सा अत्रैव वासं निर्णीतवती। विषादग्रस्तताकाले तस्याः इच्छायाः विरुद्धतया आचरणम् औचित्यं न आवहति इति मत्वा तस्याः पुत्रेण सुरेश्वरेण मया च तस्याः इच्छा एव पुरस्कृता। सुरेश्वरे ऑस्ट्रेलियादेशं प्रति गते तस्याः विषण्णमनस्कतायाः अपसरणाय मया महान् प्रयत्नः करणीयः अभवत्। भवन्तौ सहैव अटतः बहुधा कार्यक्रमान् गच्छतः इत्येवं श्रुतं मया। आम्, तस्याः साहाय्यकरणं स्वकर्तव्यम् अमन्ये अहम्। वस्तुतः हरिहरेश्वरः यदा जीवति स्म, सुरेश्वरकुटुम्बं यदा भारते आसीत्, तदा मया यत् प्रीतिस्नेहादिसुखम् अनुभूतं तत् नितराम् असदृशम्। त्वं सकुटुम्बं दूरे आसीः। तव मातुः मरणात् या एकाकिता मां बाधते स्म, तां तेषां प्रीतिस्नेहादयः न्यवारयन्। तस्य उपकारस्य प्रत्युपकारत्वेन मया किमपि करणीयम् आसीतेव ननु तस्य कुटुम्बस्य विषये? भवतोः अटनादिकं दृष्ट्वा केचन अपभाषणं कुर्वन्ति इति खलु वक्तुम् इच्छति भवान्? तत् प्रचलति इदानीमपि इति अहं जानामि। यावत् अस्माकं हृदये निष्कल्मता स्यात् तावत् अपभाषणात् भेतव्यं नास्ति इति मम चिन्तनम्।
तस्याः द्वितीयविवाहः भविष्यति अचिरातेव इति मया श्रुतम्। आम्, सा द्वितीयविवाहप्रस्तावम् अङ्गीकृतवती अस्ति। तस्याः पुत्रः अपि अत्र सम्मतिं दर्शितवान् अस्ति। अयं च विषयः तस्याः वैयक्तिकः, तस्य विमर्शं कर्तुं नास्ति अस्माकम् अधिकारः। तां कः परिणेष्यति इति विचारः अद्यापि रहसि एव अस्ति इति श्रूयते। किं परोक्षप्रस्तावेन भवान् एव तां परिणेष्यति इति वार्ता मया कर्णाकर्णिकया श्रुता इति उच्यताम्। आम्, तादृशं वचनं श्रुतं मया, अतः एव वस्तुस्थितिः ज्ञातुम् इष्टा। अहं यदि अन्यां परिणेतुम् इच्छेयं तर्हि तत्र तव आपत्तिः स्यात् किम्? किम् उत्तरं वक्तव्यमिति क्षणकालं यावत् न ज्ञातं प्रणीतेन। किञ्चित् कालानन्तरं सः अवदत्, मम तु कापि आपत्तिः नास्ति। मम पत्नी कदाचित् असजतां पश्येत् अत्र, सा कष्टेन समाधातव्या भवेत्। किन्तु जनाः बान्धवाश्च एतद्विषये किं वदेयुः इति चिन्ता मम। जनाः बान्धवाः वा किं वदेयुः इति तु अन्यः विषयः। अस्माकं मनः किं वदति इत्येतत् भवति प्रमुखम्। मम सम्पदः उत्तराधिकारी त्वमेव। अहं यदि अन्यां परिणयेयं तर्हि मदीया सम्पत्तिः विभक्ता भवेत् सहजतया। तदा भवता अल्पमेव प्राप्येत। भवतः सम्पदः विषये न कदापि चिन्तितं मया। भगवतः अनुग्रहेण प्रतिमासं मया प्रभूतं वेतनं प्राप्यते एव। पश्चिमे वयसि किम् एतत् चापलम् अस्य वृद्धस्य इति भावः प्राप्येत ननु? आम्, तथा भाति क्वचित्, किन्तु विदेशेषु एतादृशाः विवाहाः प्रवर्तन्ते बहुधा। तादृशी घटना मम गृहे अपि प्रवृत्ता इति मत्वा समाधानं प्राप्तव्यं मया। ताता, स्पष्टतया वद, किं भवान् माधवीवर्यां परिणेतुम् उद्यतः अस्ति? पश्य वत्सा, यदि द्वितीयपरिणये मम इच्छा स्यात् तर्हि त्वाम् अहं वदेयमेव। त्वत्पुरतः विषयस्य उपस्थाने नास्ति मम सङ्कोचः, भीतिः वा। अतः अस्थाने सन्देहः मास्तु एव। विषयासक्तिः मां न बाधते। अतः ताम् अन्यां वा न परिणेष्यामि अहं। तत्र सर्वथा अनासक्तः अहं। सा तु एतादृशं जीवनम् अभ्युपगतवती। तां यः परिणेतुम् इच्छति सः मम सुहृत् एव। सः अस्ति विधुरः। द्वितीयविवाहे तस्य आसक्तिः अस्ति इति ज्ञात्वा मया एव सः आदौ माधव्याः गृहं प्रति आनीतः परिचयकारणाय। तौ एकान्ते आधिक्येन यथा भवेतां तथा अपि अवधानं दत्तं मया। परिचयः स्नेहसीमाम् अतिक्रम्य अनुरागदशां प्राप्तुं यदा उद्यतः तदा माधवी अनुरागप्रस्तावं निराकृतवती। सा आजीवनम् एकाकितया स्थातुं न अर्हति इति जानामि अहम्। अतः मया मम सुहृदः परिणयविषये अनुरोधः कृतः। अनयोः विवाहसम्बन्धस्य योजने मध्यवर्तित्वेन मया एव श्रमः कृतः। अन्ते तया अङ्गीकारः सूचितः। उद्योगकर्तरि पुत्रे पौत्रे च विद्यमाने अपि अनया। पश्य वत्सा, अद्यत्वे समाजव्यवस्था सर्वथा परिवृता अस्ति। पश्चिमे वयसि तया स्वीयम् आलम्बनं चिन्तितं। तत्र अनौचित्यं किम् अस्ति? यद्यपि सा मम औरसभगिनी न, तथापि नैकट्यकारणतः तस्यां भगिनी भावः अस्ति मम। तस्याः जीवनम् आनन्दमयं भवतु इति ममापि अभिलाषः। अतः एव अयं विवाहः प्रोत्साहितः मया। ताता, सा अन्यं परिणयति यत् तत् भवती विषादं किं न अजनयत्? मम विषादः किमर्थं भवेत् इति उक्त्वा क्षणं विरम्य अनन्तेशः पुनः अवदत्, अवगच्छामि तव प्रश्नस्य आशयं। भगिनीभावात् ऋते
अन्यया दृष्ट्या सा कदापि न दृष्टा मया। एकान्तजीवनमेव मम प्रियम्। अतः विषादस्य प्रसक्तिः एव नास्ति अत्र। या पतिप्रीतिं स्मरन्ती पुत्रेण सह विदेशम् अगच्छन्ती गृहे एव अवसत्, सा इदानीं तां प्रीतिम् उपेक्ष्य अन्यस्य परिणयने आसक्ता दृश्यते इति तु वयं यथा चिन्तयेम तथैव सर्वैः अपि व्यवहरणीयम् इति न चिन्तनीयम्। रुचिभेदस्य पुरस्करणे सङ्कोचः न करणीयः अस्माभिः। सा पतिप्रीतिं विस्मृतवती इति न भाति, किन्तु आलम्बनम् आवश्यकम् इति भावस्य प्राबल्यं जातम् इत्यतः सा एतादृशं निर्णयं कृतवती स्यात्। केनचित् विधुरेण क्रियमाणः अन्यपरिणयः समाजेन यदि अङ्गीक्रियेत, तर्हि विधवायाः तादृशं कृत्यं किमर्थं न अनुमन्येत? तर्कः अन्यः, हृदयव्यवहारः अन्यः। हृदयव्यवहारः तर्कं न अवलम्बते, अतः तर्कदृष्ट्या न द्रष्टव्यः एव सः।